नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे अद्य त्रयस्त्रिंशदधिकद्विशततमे भवतां सर्वेषां स्वागतमस्ति। विगते पाठे पीजी वर्णे इति धातोः किंच मतान्तरेण प्रिजी इत्यस्यापि धातोः ततः पूर्ववर्तिनां च केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे ब्रिजी वर्जने इत्यारभ्य केषाञ्चित् धातूनां यथाशक्यं रूपाणि उच्यन्ते। धातुः अस्ति ब्रिजी, अयम् ईदित् वर्तते। दीर्घस्य ईकारस्य इत्संज्ञा अत्र अस्ति, अतः इदित् नास्ति। इदित्वा भावात् अस्य नुमागमो न भवति। ब्रिज धातुः वर्तते, अनुबंध बिन्दुर्मुक्तः धातुः ब्रिज धातुः। अस्य ब्रिज धातोः रूपाणि लटिलकारे तादीनां प्रत्ययानां ङित्वात् किङिति च इति धातोर्गुणनिषेधे ब्रिज धातोः जकारस्य तकारे झलि परे किं भवति? चोः कुः इति कुत्वं। जकारस्य कुत्वं गकारः, गकारस्य चर्त्वं ककारः। तेन प्रथम पुरुषैकवचने लटि रूपं भवति वृक्ते। द्विवचने बहुवचने च प्रत्ययः अजादिः अस्ति, अतः तत्र वर्णसम्मेलने रूपं सिद्ध्यति ब्रिजाते ब्रिजाते। मध्यम पुरुषैकवचने थासः स्थाने से इति आदेशे ब्रिज से जकारस्य चोहकुः इति कुत्वे गकारे, गकारस्य खरिच इति चर्त्वे ककारे, ककारात् परस्य सकारस्य षत्वे कषयोः योगे क्ष इति रूपे रूपं भवति वृक्षे। इदं तिङन्तं पदम् अस्ति। वृक्ष शब्दस्य सप्तम्येक वचने अपि वृक्षे इति रूपं भवति, तत् सुबन्तं पदं भवति। अत्र लटि मध्यम पुरुषैक वचने ब्रज धातोः रूपं भवति वृक्षे। द्विवचने ब्रिजाथे, बहुवचने वृग्ध्वे। ब्रिज ध्वे जकारस्य कुत्वे गकारे वृग्ध्वे। अत्र चर्तु प्रसंगो नास्ति, हरिपरे भवति। उत्तम पुरुषे इति इकारस्य एकारे ब्रिज ए सम्मेलने ब्रिजे। द्विवचने बहुवचने च वहेश्च महेश्च इकारस्य एत्वे सम्मेलने ब्रिजवहे ब्रिजमहे। एवं च लटि रूपाणि सन्ति वृक्ते ब्रिजाते ब्रिजते, वृक्षे ब्रिजाते वृग्ध्वे, ब्रिजे ब्रिजवहे ब्रिजमहे। लटि रूपाणि ग्रंथे लिखितं दन्त्योष्ठ्यादिः। अयं धातुः दन्त्योष्ठ्यादिः वर्तते, अर्थात धातोः आदिः वकारः अस्ति। यः दन्त्योष्ठ्यो भवति, वकारस्य दन्तोष्ठम् अर्थात बकारादिः नास्ति, ओष्ठ्यादिः नास्ति। ईदित् दीर्घः इकारः इत्संज्ञकः वर्तते, तेन नुमागमा भावः। वृक्ते प्रथम पुरुषैकवचने रूपं, ब्रिजाते प्रथम पुरुष द्विवचने, वृक्षे मध्यम पुरुषैकवचने। इत् इत्यन्ये, अन्ये व्याख्याकाराः वदन्ति यत् अयं धातुः इदित् वर्तते, ह्रस्व एव इकारः अत्र इत्संज्ञकः अस्ति। तेषां मते
इदित्वात् नुम भवति। नुमि कृते धातुः भवति बृञ्ज। तस्य धातोः रूपाणि बृङ्क्ते, बृञ्जाते, बृञ्जते, बृङ्क्षे, बृञ्जाते, बृङ्ग्ध्वे, वृञ्जे, वृञ्जवहे, वृञ्जमहे। लिटि बृज धातोः वब्रिजे, वब्रिजाते, वब्रिजिरे, वब्रिजिषे, वब्रिजाते, वब्रिजिद्वे, वब्रिजे, वब्रिजिवहे, वब्रिजिमहे। बृञ्ज धातोः वब्रिञ्जे, वब्रिञ्जाते, वब्रिञ्जिरे, वब्रिञ्जिषे, वब्रिञ्जाते, वब्रिञ्जिद्वे, वब्रिञ्जे, वब्रिञ्जिवहे, वब्रिञ्जिमहे। लुटि धातुः यदि ब्रिज अस्ति तर्हि तस्य तासि परे उपधा गुणो भवति। ऋकारस्य गुणे रपरत्वे वर्ज इति धातुरूपं जायते। तत्र प्रत्यय सम्मेलने वर्जिता, वर्जितारौ, वर्जितारः, वर्जितासे, वर्जितासाते, वर्जिताद्वे, वर्जिताहे, वर्जितास्महे, वर्जितास्महे। वृञ्ज धातोः वृञ्जिता, वृञ्जितारौ, वृञ्जितारः, वृञ्जितासे, वृञ्जितासाथे, वृञ्जिताद्वे, वृञ्जिताहे, वृञ्जितास्महे, वृञ्जितास्महे। एवमेव लिटि लकारे तत्रापि स्य प्रत्यये परे धातोः गुणे रपरत्वे वर्जिष्यते, वर्जिष्येते, वर्जिष्यन्ते, वर्जिष्यसे, वर्जिष्येथे, वर्जिष्यद्वे, वर्जिष्ये, वर्जिष्यावहे, वर्जिष्यामहे। वृञ्ज धातोः वृञ्जिष्यते, वृञ्जिष्येते, वृञ्जिष्यन्ते, वृञ्जिष्यसे, वृञ्जिष्येथे, वृञ्जिष्यद्वे, वृञ्जिष्ये, वृञ्जिष्यावहे, वृञ्जिष्यामहे। लोटि लड्बत् बृज धातोः वृक्तां, वृजातां, वृजतां, वृक्ष्व, वृजातां, वृग्ध्वं, वृजे, वृजै, वृजाव, वर्जै। आडुत्तमस्य पिच्च आडागमः पित् भवति। अपिच्च ङिन्न, यः पित् भवति स ङित् न भवति। ङित्वा भावात् त्रिषु अपि वचनेषु धातोर्गुणो भवति। ऋकारस्य गुणे रप्रत्वे वर्जै, वर्जावहै, वर्जामहै इति रूपम् इति ध्यातव्यम्। बृञ्ज धातोः बृङ्क्तां, बृञ्जातां, बृञ्जतां, बृङ्क्ष्व, बृञ्जातां, बृङ्ध्वं, बृञ्जै, बृञ्जावहै, बृञ्जामहै। लङि बृज धातोः अबृक्त, अबृजाताम्, अबृजत, अबृक्थाः, अबृजाताम्, अबृग्ध्वम्, अबृजि, अबृजवहि, अबृजमहि। वृञ्ज धातोः अबृङ्क्त, अबृञ्जाताम्, अबृञ्जत, अबृङ्क्थाः, अबृञ्जाताम्, अबृङ्ग्ध्वम्, अबृञ्जि, अबृञ्जवहि, अबृञ्जिमहि। विधिलिङ्गि स्युडागमे सुडागमे तयोः सकारयोः लिङ्गः सलोपोऽनन्त्यस्य इति लोपे प्रत्ययानां ङित्वात् किङिच्च इति गुणनिषेधे सम्मेलने वृजीत, वृजीयातां, वृजीरन्, वृजीथाः, वृजीयातां, वृजीध्वं, वृजीय, वृजीवहि, वृजीमहि। वृञ्ज धातोः वृञ्जित, वृञ्जीयातां, वृञ्जीरन्, वृञ्जिथाः, वृञ्जीयातां, वृञ्जिध्वं, वृञ्जीय, वृञ्जीवहि, वृञ्जीमहि। आशीर्लिङ्गि तत्र स्युडागम विशिष्टे प्रत्यये परतः धातोः गुणो भवति। अत्र प्रत्ययाः ङितः न सन्ति यतोहि अयम् आर्धातुकलकारः। सार्वधातुकप्रत्ययाः ङितो भवन्ति सार्वधातुकमपित् इति सूत्रेण। अतः उपधागुणे रपरत्वे रूपाणि भवन्ति। बृजधातोः वर्जिशिष्ट, वर्जिशीयास्तां, वर्जिशीरन्, वर्जिशिष्ठाः, वर्जिशीयास्तां, वर्जिशीध्वं, वर्जिशीय, वर्जिशीवहि, वर्जिशीमहि। वृञ्ज धातोः वृञ्जिशिष्ट, वृञ्जिशीयास्तां, वृञ्जिशीरन्, वृञ्जिशिष्ठाः, वृञ्जिशीयास्तां, वृञ्जिशीध्वं,
वृञ्जिषीय वृञ्जिषीवहि वृञ्जिषीमहि। अग्रे लुङि लकारे तत्रापि सिचः इडागमो भवति। धातोः उपधा गुणो भवति सिचि परे। रूपाणि भवन्ति ब्रज धातोः अवर्जिष्ट अवर्जिषाताम् अवर्जिषत अवर्जिष्ठाः अवर्जिषाताम् अवर्जिध्वम् अवर्जिध्वम् अवर्जिषि अवर्जिष्महि अवर्जिष्महि। बृञ्ज धातोः अबृञ्जिष्ट अबृञ्जिषाताम् अबृञ्जिषत अबृञ्जिष्ठाः अबृञ्जिषाताम् अबृञ्जिध्वम् अबृञ्जिषि अबृञ्जिष्महि अबृञ्जिष्महि। लृङि ब्रज धातोः अवर्जिष्यत अवर्जिष्येताम् अवर्जिष्यन्त अवर्जिष्यथाः अवर्जिष्येताम् अवर्जिष्यध्वम् अवर्जिष्ये अवर्जिष्यावहि अवर्जिष्यामहि। बृञ्ज धातोः अबृञ्जिष्यत अबृञ्जिष्येताम् अबृञ्जिष्यन्त अबृञ्जिष्यथाः अबृञ्जिष्येताम् अबृञ्जिष्यध्वम् अबृञ्जिष्ये अबृञ्जिष्यावहि अबृञ्जिष्यामहि। एवं च मतभेदेन ब्रज धातोः अपि वृञ्ज धातोः अपि रूपाणि उक्तानि। वर्जनं वर्जना इत्यादीनि रूपाणि अस्यैव धातोः सन्ति। णिचि वर्जयति ब्रज धातोः णिचि प्रत्यये कृते वर्जि इति णन्तात् धातोः रूपं भवति वर्जयति वर्जयित्वा। अग्रे धातुः वर्तते प्रीचि संपर्चने। अयमपि धातुः ईदित् वर्तते न तु इदित्। अतः इदित्वाभावात् नुम् न भवति। ऋच धातुः अस्ति अयमपि लघुपधः अस्ति। बृज धातुवत् अस्यापि धातोः रूपाणि भवन्ति। यथा बृज धातोः तथैव पृच धातोः। लटि पृक्ते पृचाते पृचते पृक्षे पृचाथे पृग्ध्वे पृचे पृच्वहे पृच्महे। लिटि पपृचे पपृचाते पपृचिरे पपृचिषे पपृचाथे पपृचिध्वे पपृचे पपृचिवहे पपृचिमहे। लुटि तासि परे उपधा गुणो भविष्यति। पर्चिता पर्चितारौ पर्चितारः पर्चितासे पर्चितासाथे पर्चिताध्वे पर्चिताहे पर्चितास्महे पर्चितास्महे। पर्चि इति रूपं श्रुत्वा हासः उत्थितः। परन्तु अद्यत्वे सयुगः अपि गतः। अद्य आवश्यकता नास्ति। यत्किमपि लिख्यते उत्तरपुस्तिकायां तदुपरि एव प्रतिशतं 90 अङ्काः दीयन्ते। यत्किञ्चिदपि लिखन्तु। लघुशब्देन्दुशेखरस्य उत्तरपुस्तिकायां हनुमान चालीसां वा लिखन्तु। गालिकाः वा लिखन्तु। प्रतिशतं 80-90 अङ्काः तु लभ्यन्ते एव निश्चयेन। अग्रे कस्य धातोः रूपाणि कस्मिन् लकारे रूपाणि उक्तानि? लुटि लकारे। लृटि अपि स्य प्रत्यये परे धातोः उपधा गुणो भवति। पर्चिष्यते पर्चिष्येते पर्चिष्यन्ते पर्चिष्यसे पर्चिष्येथे पर्चिष्यध्वे पर्चिष्ये पर्चिष्यावहे पर्चिष्यामहे। लोटि लड्बत् पृक्तां पृचातां पृचतां पृक्ष्वा पृचातां पृग्ध्वं पर्चै पर्चै। आडागमे आडागम विशिष्टस्य प्रत्ययस्य पित्वात् धातुर्गुणो भवति। पर्चै पर्चावहै पर्चामहै।
लङि अपृक्त अपृचाताम अपृचत अपृक्थाः अपृचाताम अपृग्ध्वम अपृचि अपृचवहि अपृचमहि। विधिलिंगी प्रीचित प्रीचीयाताम प्रीचिरन प्रीचिथाः प्रीचीयाताम प्रीचिध्वम प्रीचीय प्रीचिवहि प्रीचिमहि। आशीर्लिंगी स्युटी स्युडागम विशिष्ट प्रत्यय से इडागमे धातुर गुणेर प्रत्वे परचिशिष्ट परचिशीयास्ताम परचिशीरन परचिशिष्ठा परचिशीयास्थाम परचिशीध्वम परचिशीय परचिशीवहि परचिशीमहि। लुङि अपि तद्वत् अपरचिष्ट अपरचिषाताम अपरचिषत अपरचिष्ठा अपरचिषाताम अपरचिध्वम अपरचिध्वम अपरचिषि अपरचिष्वहि अपरचिष्महि। लिङि अपरचिष्यत अपरचिष्येताम अपरचिष्यन्त अपरचिष्यथाः अपरचिष्येताम अपरचिष्यध्वम अपरचिष्ये अपरचिष्यावहि अपरचिष्यामहि। संपर्क अस्मादेव धातोः संपूर्वकात् प्रच धातोः संपर्क शब्दः घञ् सिद्ध्यति। एवं प्रकारेण ये अनुदात्ताः धातवः उक्ताः प्रीचि संपर्चने इति यावत् कम धातुम आरभ्य ईरगतौ इति धातुम आरभ्य प्रीचि संपर्चने इति धातुम यावत् एते धातवः अनुदात्तेतः सन्ति ते आत्मनेपदिनः पूर्णतां गताः। अग्रे शुङ् धातुः शिङ् धातुः ङितौ वर्तेते तेन ङित्वात् एव आत्मनेपदिनौ स्तः। तत्र प्रथमं शुङ् धातुः अस्ति। शुङ् प्राणी गर्भ विमोचने प्रसवे अर्थे शुङ् धातुः अस्ति। ङित् वर्तते ङित्वात् आत्मनेपदी अस्ति। श्रोपदेशः अस्ति धात्वादेः शः सः मूर्धन्य शकारस्य दन्त्य सकारादेशो भवति तेन सु इति धातुरूपं जायते। लटि लकारे लटः स्थाने तादि प्रत्ययादेशे शपि शपो लुकि तादि प्रत्ययानां ङित्वात् धातोः उकारस्य प्राप्तस्य गुणस्य किङ् च इति निषेधे प्रत्यये टेः एत्वे रूपाणि सिद्ध्यन्ति। अजादि प्रत्यये परतः धातोः ऊकारस्य स्थाने उवङ् आदेशो भवति। अचिष्णु धातु भ्रुवाङ् योर्यङ्गौ इति सूत्रेण तेन लटि रूपाणि भवन्ति। सूते सुवाते सुवते सूषे सुवाते सुध्वे सुवे सुवहे सुमहे। सुबात से क्या क्या इत्यस्मिन् अर्थे सु इति शब्दः प्रयुज्यते। लिटि लकारे सुधातोर्लिटि लिटः स्थाने तादेशे तस्य एषादेशे धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे ह्रस्वः इति सूत्रेण दीर्घस्य उकारस्य स्थाने ह्रस्वादेशे सु सु अग्रे ए इति वर्तते। सु सु ए। उत्तरखण्डे सकारस्य आदेशप्रत्यययोः इति मूर्धन्यादेशे तो ही आदेशरूपः सकारः वर्तते। उपदेशे तु मूर्धन्यः आसीत् तस्य धात्वादेशः सः इति सूत्रेण आदेशः सकारः जातः। तो आदेशरूपः यः सकारः सः इणः परः अभ्यासे सु इत्यत्र इण् उकारः तस्मात् परः वर्तते आदेशरूपः सकारः तस्य सकारस्य
मूर्धन्यादेशो भवति। सु शु अग्रे ए इति वर्तते। अत्र उकारस्य उभङ्गादेशो भवति। उभङ्गी कृते किं रूपं जायते? सुषुवे, सुषुवे, सुषुवाते, सुषुवीरे, सुषुविषे। अत्र चिन्तनीयं सुषुविषे इत्यत्र सु धातुः सेट् वर्तते अनिट् वा वदन्तु? सु धातुः सेट् वर्तते अथवा अनिट् वर्तते? किम्? कारिका न स्मर्यते। अजन्तेषु ऊदन्ताः धातवः सेटः सन्ति। ऊदृडीदन्तैर् यौति रुक्ष्णु शिङ्ष्णु नुक्चु श्वीडिङ् श्रीभिः वृङ् व्रियभ्यां च विनैकाचो जन्तेषु नियताः स्मृताः। ऊदन्ताः धातवः सेटः सन्ति, अतः अयं सुधातुः सेट् वर्तते। परन्तु स्वरति सूति सूयति धूयोदितो वा इति सूत्रेण सूति, सूति अर्थात् लुग् विकरणः आदादिकः योऽयं शुङ् प्राणिगर्भ विमोचने इति धातु। किंच सूयतिः, सूयतिः अर्थात् शन विकरणः दैवादिकः यः शुङ् प्राणि प्रसवे इति धातुः। उभावपि धातुः अनेन सूत्रेण वेट्कौ भवतः। स्वरत्यादीनां किं भवति? इडागमो विकल्पे न भवति। स्वरति सूति सूयति धूय उदितः एते धातवः वेट्काः सन्ति। ततेन स्वरति सूति इति सूत्रेण थासः से आदेशे से इति प्रत्ययस्य इडागमः विकल्पेन प्राप्तः। तं प्राप्तं विकल्पं बाधित्वा इडागमस्य निषेधः क्रियते। केन सूत्रेण? निषेधसूत्रं वदन्तु। श्रीकः किति। लिडादेशाः प्रत्ययाः कितः सन्ति? असंयोगाल् लिट् कित्। तेन कित् प्रत्यय विषये किं भवति? इडागम निषेधो भवति। श्रीधातोः उगन्ताच्च धातोः परयोः गित् कितोः इण् न। अयम् उगन्तः धातुः अस्ति सुधातुः, तस्मात् परः कित् प्रत्ययः वर्तते लिडादेशः, तस्य इडागम निषेधः प्राप्तः। केन सूत्रेण? स्विकः किति इति सूत्रेण। तं निषेधं बाधित्वा अत्र लिटि लकारे क्रादि नियमेन नित्यम् इडागमो भवति। क्री श्री भ्री भ्री स्तु द्रु श्रु श्रुवो लिटि प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् इण निषेधः। उत्तम। स लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः। तेन क्रादिनियमेन अत्र नित्यम् इडागमो भवति। शे प्रत्ययस्य इडागमे कृते सुषु ईशे इति रूपं जातम्। उकारस्य उभङ्गादेशे सु धातोः सकारस्यापि अभ्यासात् परस्य किंच से प्रत्ययावयव सकारस्यापि किं भवति? षत्वम् आदेश प्रत्यययोः इत्यनेन। धातु सकारस्य आदेशरूपत्वात् अप्रत्यय सकारस्य प्रत्ययावयवत्वात् उभयोः सकारयोः षत्वं भवति। किं रूपं जातं? सुषुविषे। अग्रे सुषुवाथे सुषुविद्वे सुषुविड्वे सुषुविषे सुषुविवहे सुषुविमहे। लिटि लकारे सर्वत्र क्रादिनियमेन नित्यम् इडागमः। तेन लिटि रूपाणि जातानि। सुषुवे सुषुवाते सुषुविरे सुषुविषे सुषुवाते सुषुविड्वे सुषुविद्वे सुषुवे सुषुविवहे सुषुविमहे। अग्रे दुडादिषु लकारेषु बलाद्यार्धातुकस्य इडागमः स्वरति सूति सूय सूति इति सूत्रेण विकल्पेन भविष्यति। तेन लुटि इडागम पक्षे धातोः होतासि परे गुणे अवादेशे सविता सवितारौ सवितारः सवितासे सवितासाथे सविताद्वे सविताहे सवितास्महे सवितास्महे। इडागम भावे
सोता सोतारौ सोतारा सोता से सोता साथे सोता द्वे सोता हे सोतास्महे सोतास्महे एवमेव लृटि इडागम पक्षे सविष्यते सविष्येते सविष्यन्ते सविष्यसे सविष्येते सविष्यद्वे सविष्ये सविष्यावहे सविष्यामहे इडागमा भाव पक्षे शोष्यते शोष्येते शोष्यन्ते शोष्यसे शोष्येते शोष्यद्वे शोष्ये शोष्यावहे शोष्यामहे लोटी यथा लटी तद्वत् सूताम सुवाताम सुबताम सुष्व सुबाथाम सुध्वम उत्तम पुरुषे आडागमे कृते आड विशिष्ट प्रत्ययस्य पित्वात् पित्वेन ङित्वा भावात् गुणः प्राप्तः सार्वधातुकार धातुकयोः इति सूत्रेण धातोः गुणः प्राप्तः किन्तु स गुणः निषिध्यते केन सूत्रेण निषिध्यते भूधातौ एव पठितं तत् सूत्रं लुङिलकारे अभूत् इत्यत्र गुणः कस्मान्न भवति अभूत् इत्यत्र तिपि प्रत्यये परे भूधातोः उकारस्य गुणः कस्मान्न भवति गुणनिषेधकं सूत्रं किमपि तत्र उल्लिखितं वर्तते भूसुवोस्तिङे भू सु एतयोः सार्वधातुके तिङि परे गुणो न भवति तेन अत्रापि निषिध्यते तत्र भूधातुः अत्र सुधातुः सुधातोः सार्वधातुके अङिति अपि पिति अपि प्रत्यये परतः प्राप्तस्य गुणस्य निषेधो भवति गुणनिषेधे कृते उबङ्गादेशे रूपं भवति किं सुवै सुवावहै सुवामहै लिखितं ग्रन्थे किं लिखितम् अस्ति सूते लटि लकारे प्रथम पुरुषैक वचने सुषे मध्यम पुरुषैक वचने सुषुवे लिटि लकारे प्रथम पुरुषैक वचने सुषुविषे मध्यम पुरुषैक वचने सोता सविता लुटि इडागम विकल्पेन रूपद्वयं भूसुवोः इति गुणनिषेधः सुवै भूसुवोस्तिङ् इति सूत्रेण गुणः निषिध्यते अतः उवङ्गादेशो भवति लोटि रूपम् उक्तम् अग्रे लङि किं रूपम् असूत असुवाताम असुवत असूथाः असुवाथाम असुध्वम असुवि असुवहि असुमहि विधिलिङ्गि सुवीत सुवीयाताम सुवीरन सुवीथाः सुवीयाथाम सुवीध्वम सुवीय सुवीवहि सुवीमहि आशीर्लिङ्गि इडागम विकल्पे इडागम पक्षे सविशिष्ट सविशियास्ताम सविशीरन सविशिष्टाः सविशियास्ताम सविशीध्वम सविशीध्वम सविशीय सविशीवहि सविशीमहि इडागमा भावे सोष्टिष्ट सोषियास्ताम सोषीरन सोषिष्ठाः सोषियास्ताम सोषिध्वम सोषीय सोषिवहि सोषिमहि लुङि इडागम पक्षे असविष्ट असविषाताम असविषत असविष्ठाः असविषाताम असविध्वम असविषि असविष्वहि असविष्महि इडागमा भावे असोष्ट असोषाताम असोषत असोष्ठाः असोषाताम असोध्वम असोषि असोष्वहि असोष्महि एवं लृङि इडागम पक्षे असविष्यत असविष्यताम असविष्यन्त इत्यादीनि इडागमा भावे असोष्यत असोष्येताम असोष्यन्त एवं प्रकारेण शुङ् धातोः अपि सर्वाणि रूपाणि निगदितानि अत्रैव भवतु पाठविरामः ओम शान्तिः शान्तिः शान्तिः।